महिम्नः पन्थानं मदनपरिपन्थिप्रणयिनि प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः। तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसो विपाकः त्वत्पादस्तुतिविधिषु जल्पाकयति मां। गळग्राही पौरन्दरपुरवनीपल्लवरुचां धृतप्राथम्यानाम् अरुणमहसाम् आदिमगुरुः समिन्धे बन्धूकस्तबकसहयुध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानाम् अरुणिमां। मराळीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोद्यानतरवे तमस्काण्डप्रौढि प्रकटनतिरस्कारपटवे जनोऽयं कामाक्ष्याः चरणनளிनाय स्पृहयते। वहन्ती सैन्दूरीं सरणिम् अवनं रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्याः स्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनளிनकान्तिर्विजयते। प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडा वियति गृहमेधी हिमकरः ययोः सान्ध्यां कान्तिं वहति सुषमाभिः चरणयोः तयोर्मे कामाक्ष्याः हृदयम् अपतन्द्रं विहरताम्। ययोः पीठायन्ते विबुधमुकुटीनां पटलिकाः ययोः सौधायन्ते स्वयमुदयभाजो भणितयः ययोर्दासायन्ते सरसिजभवाद्याः चरणयोः तयोर्मे कामाक्ष्याः दिनमनुवरीवर्तु हृदयम्। नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी स्फुरन्ती कामाक्ष्याः चरणरुचिसन्ध्या विजयते। विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलहप्ररोहं कामाक्ष्याः चरणयुगळी सा विजयते। सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणी ज्योतिररुणैः भृतं कान्त्यम्भोभिः विसृमरमरन्दैः सरसिजैः विधत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीम्। रजःसंसर्गेऽपि स्थितम् अरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दधदपि सदा मन्दगतितां विधत्ते कामाक्ष्याः चरणयुगम् आश्चर्यलहरीम्। जटाला मञ्जीरस्फुरदरुणरत्नांशुणिकरैः निषीदन्ती मध्ये नखरुचिझरी गाङ्गपयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां धत्ते तव चरणपाथोजयुगळी। तुलाकोटिद्वन्द्वक्वणितभणिता भीतिवचसोः विनम्रं कामाक्षि विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहरपुरन्ध्रीचरणयोः। भवानी द्रुह्येतां भवनिबिडिदेभ्यो मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणात् धूर्जटिजटाकुटीरा शोणाङ्कं वहति वपुरेणाङ्ककलिकाम्। पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवशाः वलन्तो व्यातन्वन्ति अहमहमिकां माधवमुखाः। बलाकामालाभिः नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपाथोजकिरणाः। स रागः सद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकं कथङ्कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षि प्रकटयति कैवल्यसरणिम्। जपालक्ष्मीशोणका जनितपरमज्ञाननളിनी विकासव्यासङ्गः विफलितजगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः। नमस्कुर्मः प्रेङ्खन्मणिकटकनीलोत्पलमहःपयोधौ रिङ्खद्भिः नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वानलशिखावितर्कं कामाक्ष्याः सततम् अरुणिम्ने चरणयोः। शिवे पाशायेताम् अलघुनि तमः कूपकुहरे दिनाधीशायेतां मम हृदयपाथोजविपिने नभोमासायेतां सरसकवितारीतिसरिति त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणम्। नमस्या संसज्जन् नमुचि परिपन्थि प्रणयिनि निसर्गप्रेङ्खोलत्कुरळकुलकाला हि शबले नखच्छाया दुग्धोदधि पयसि ते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमा। कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थिप्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरीतापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसम्। ययोः सान्ध्यं रोचिः सततम् अरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्याः मनसि चरणौ तौ तनुमहे। जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ गवेष्यं कामाक्षि ध्रुवम् अकृतकानां गिरिसुते गिरामैदम्पर्यं तव चरणपद्मं विजयते। कृतस्नानं शास्त्रामृतसरसि कामाक्षि नितरां दधानं वैशद्यं कलितरसमानन्दसुधया अलङ्कारं भूमेः मुनिजनमनश्चिन्मय महापयोधेरन्तस्थं तव चरणरत्नं मृगयते। मनोगेहे मोहोद्भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षि प्रसृमरतमोवञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते। कवीनां चेतो।